श्रीसूक्तम्। श्रीगणेशाय नमः। हरिः ॐ। हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीम् अनपगामिनीं यस्यां हिरण्यं भिन्देयं गामश्वं पुरुषाणाम् अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीम् श्रियं देवीमुपौवये श्रीर्मा देवी जुषताम् तां सोऽस्मितां हिरण्यप्राकाराम् आर्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थिता पद्मवर्णां तामिहोपौवये श्रियम् चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियल्लोके देवजुष्टामुदाराम् तां पद्मिनीमिं शरणमहं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वां ऋणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसानुदन्तु मायान्तरायाश्च बाह्यालक्ष्मीः उपैतु मां देवसखा कीर्तिश्च मणिना सह प्रादुर्भूतोऽसुराष्ट्रेऽस्मिन् कीर्तिं वृद्धिं ददातु मे क्षुत्पिपासामलां ज्येष्ठाम् अलक्ष्मीं नाशयाम्यहम् अभूतिम् असमृद्धिं च सर्वाण्निर्णुद मे गृहात् गन्धद्वारां दुराधर्षान् नित्यपुष्टां करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपौवये श्रियम् मनसः कामम् आकुतिं वाचः सत्यम् अशीमहि पशूनां रूपमन्नस्य मयि श्रेयतां यशः कर्दमेन प्रजाभूता मयि सम्भवः कर्दमा श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपः सृजन्तु स्निग्धानि चिक्लीतवसमे गृहे निच देवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीम् चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः आर्द्रां यः करिणीं यष्टिं सुवर्णां हेममालिनीम् सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीम् अनपगामिनीम् यस्यां हिरण्यं प्रभूतं गावो दास्योश्वान् विन्देयं पुरुषानहम् फलश्रुति यः शुचिः प्रयतो भूत्वा जुहुयादाज्यमन्वहम् सूक्तं पञ्चदशर्चञ्च श्रीकामः सततं जपेत् पद्मानने पद्मौरु पद्माक्षि पद्मसम्भवे तन्मे भजसि पद्माक्षि येन सौख्यलभाम्यहम् अश्वदायै गोदायै धनदायै महाधने धनं मे जुषतां देवि सर्वकामांश्च देहि मे पद्मानने पद्मविपद्मपत्रे पद्मप्रिये पद्मदलयताक्षी विश्वप्रिये विश्वमनोनुकुले
तत्पादपद्मं मयि सन्निधत्स्वम् पुत्रपौत्रं धनं धान्यं हस्त्यश्वादिगवेरथम् प्रजानां भवसि माता आयुष्मन्तं करोति मे धनमग्निर्धनं वायुर्धनं सूर्यो धनं वसुः धनमिन्द्रो बृहस्पतिर्वरुणं धनमस्तु ते वैनतेय सोमं पिबतु वृत्रः सोमं धनस्य सोमिनो मह्यं ददातु सोमिनः न क्रोधो न च मात्सर्यन् न लोभो नाशुभामती भवन्ति कृतपुण्यानां भक्तानां श्रीसूक्तम् जपेत् सदा सरसिजनिलये सरोजहस्ते धवलतरांशुक गन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवन बुतिकरि प्रसीद मह्यम् विष्णुपत्नीं क्षमां देवी माधवीं माधवप्रियां लक्ष्मीं प्रियसखि देवीं नमाम्यच्युतवल्लभाम् महालक्ष्म्यै च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात् श्रीवर्चस्वम् आयुष्यम् आरोग्यम् अविधाच्छोभमानन् महीयते धनं धान्यं पशुं बहुपुत्रलाभं शतसंवत्सरं दीर्घम् आयुः ॐ शान्ति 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 श्रीसूक्तं सम्पूर्णम्।